मत्सासनानशने अभि ततो विराड जायत गिराजो अधिपुरुषः स जातो अत्यरिच्य तपश्चात् भूमिमथो पुरः तस्मात् जिज्ञास सर्वभूताः संहृतं बृहदाज्यं पशुस्तांश्चक्रे वायव्य नारण्य धान्याश्च तस्मात् जिज्ञास सर्वभूतैः सामानि जग्गीरे छन्दांसि जग्गीरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा आयाजयन्त ये केचो भयादतः गावो जग्गीरे तस्माज्जाता अजावयः तं यज्ञं बर्हिषि प्रोक्षन् पुरुखं चातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च ते यत्पुरुखं व्यदधुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादामुच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुतदस्य जलवैश्यः पर्याङ्गुशूद्रो